सत्यमसीमहे पशूनां रूपमन्यस्य उपवापेति मूर्तये नमः। सिन्दूरार्णबिन्दुकान्तिवदनं केयूरहरादिभिः दिव्यैराभरणैर्भूषितं शौक्याशौक्यप्रदम् अम्बोजागशक्तिकुडधरं रक्ताङ्गरागोज्ज्वलम् ॐ सिन्धु सूर्याभ्यां लोचनं मणिसत् कोडीरकस्थं महान्तं नागेन्द्राणसन्ततं कलियुगाम् भोजेङ्कुशं पाशकं दन्तं मञ्जुलड्डिकं च सन्ततम् अश्वध्वजे मेखला मालालङ्कृतपद्मं भजमृते यज्ञोपवीतं भजे। ॐ गां गणपत्याय नमः, गणपतिमूर्ते नमः, विनायकाय नमः, ॐ विघ्नराजाय नमः, ॐ गौरीपुत्राय नमः, ॐ गणेशाय नमः, ॐ स्कन्दास्मजाय नमः, ॐ अव्याय नमः, ॐ भूताय नमः, ॐ दक्षाय नमः, ॐ पंकजाय नमः, ॐ द्विजप्रियाय नमः, ॐ अग्निगर्भिणे नमः, ॐ इन्द्रश्रीप्रियाय नमः, महीप्रियाय नमः, ॐ सर्वप्रियाय नमः, ॐ सर्वसिद्धिप्रदाय नमः, ॐ सर्वात्मकाय नमः, ॐ सर्वदेव्याय नमः, ॐ सृष्टिकर्त्रे नमः, ॐ देवाय नमः, ॐ अनेकात्माय नमः, ॐ शिवाय नमः, ॐ बुद्धाय नमः, ॐ बुद्धिप्रदाय नमः, ॐ शान्ताय नमः, ॐ ब्रह्मधारिणे नमः, ॐ गजाननाय नमः, ॐ श्रीमात्रे नमः, ॐ सिद्धाय नमः, ॐ लम्बोदराय नमः, ॐ शूर्पकर्णाय नमः, ॐ हरिये नमः, ॐ ब्रह्मज्ञाय नमः, ॐ कालाय नमः, ॐ प्रभवे नमः, कामिने नमः, पाण्याङ्गुरुद्राय नमः, चण्डाय नमः, दुर्गावल्लभ्याय नमः, अभ्यक्तमूर्तिं अद्भुतमूर्तिं शैलान्तगणनाशवाय नमः, महागणपते नमः, बालगणपते नमः, दण्डगणपते नमः, भक्तिगणपते नमः, वीरगणपते नमः, दुर्गणपते नमः, पितृगणपते नमः, ऊर्ध्वगणपते नमः, महागणपते मानविका विद्या कुलवृद्धि। देवताब्दनो सत्पुत्र सत्पुत्र प्राप्तु सिंहस्थाने फलं विघ्नेश्वरं पादाविन्दां पुष्पवान् वेदा पुष्पवान् यावान् पुष्पवान् वदे चन्द्रमा पुष्पं पुष्पवान् यावान् पुष्पवान् वदे एवं वेद योपामायुधं वेद आयुधवान् भवति संवत्सरो वा वामायुधम् आयुधवान् भवति यः संवत्सरस्य आयुधं वेद आयुधवान् भवति आवो वै संवत्सरस्यायुधम् आयुधवान् भवति एवं वेद योपसागं वेद प्रत्यवरिसरि राजाधिराजाय संज्ञसागिनेः नमो वयं वै शरणाय मगे एकामाकामकामयश्यं कामेश्वरवै शरणोजात् कुबेराय शरणाय महाराजाय नमः युद्धेन शरण वेदोक्त मन्त्रपुष्पं समर्पयामि। ॐ यद्वाचो वाचो यद्यद्वाचो मधुमद्मधुमद्वाचो यद्यद्वाचो मधुमते वाचो मधुमद्मधुमद्वाचो वाचो मधुमत् तस्मिन् तस्मिन् मधुमद्वाचो वाचो मधुमत् तस्मिन् मधुमत् तस्मिन् तस्मिन् मधुमत् मधुमत् तस्मिन् मा तस्मिन् मधुमत् मधुमत् तस्मिन् मा तस्मिन् तस्मिन् मा धा धा मा तस्मिन् तस्मिन् मा धा मा धा धा मा धा स्वाहा स्वाहा धा मा धा स्वाहा धा स्वाहा स्वाहा धा धा स्वाहा सरस्वत्या सरस्वत्यै स्वाहा धा धा स्वाहा सरस्वत्यै स्वाहा सरस्वत्या सरस्वत्यै स्वाहा स्वाहा सरस्वत्यै सरस्वत्या इति सरस्वत्यै महागणपतये नमः। गणापचारं समर्पयामि। ॐ दशाङ्गः कुलोपेतः सुगन्धसुवर्ण हरः आग्रेयशर्वदेवानां लोकोऽयं प्रतीक्षता जगत्प्रत्ययमायुक्तं सुगन्धं सुवर्णहरम् आग्रेयशर्वदेवानां लोकोऽयं प्रतीक्षतं परमेश्वरस्वामी नमः। विशेष अन्नताम्बूल महानेवेदयामनन्तरम् आत्मनीयं समर्पयामि। सर्वोपचारार्थे पञ्चगणज्योतिः। राजाधिराजाय प्रसन्नरागिणे नमो वयं वये श्रवणाय कुर्महे समेङ्गामाकामकामाय वच्चं कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः। तद्गणेशाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ते प्रचोदयात्।